अग्निश्च मे आपश्च मे वेदश्च मावोषधयश्च मे कृष्णभक्तञ्च मे कृष्णभक्तञ्च मे काव्याश्च मे पशुमारण्याश्रयन्ते कल्पता वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वशो च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे हेमश्च मायिनिश्च मे गतिश्च मे इति रुद्राध्यायेन नवके जमके पञ्चमोऽनुवाकाः ॐ नमो भगवते रुद्राय हरः ॐ नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च परजाय च नमो जगन्याय च बुद्ध्याय च नमः सौम्याय च प्रसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च कल्याय च नमः लोक्याय च वसन्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः सुषेणाय च शोधाय च नमः सूर्याय च वमिन्दते च नमो वरनिरे च वरुदिने च नमो बिल्बिने च कवचिने च नमः श्रुताय च सुरसेनाय च हरः ॐ अग्निश्च मायन्द्रश्च मे सोमश्च मायन्द्रश्च मे सविता च मायन्द्रश्च मे सरस्वती च मायन्द्रश्च मे पूषा च मायन्द्रश्च मे बृहस्पतिश्च मायन्द्रश्च मे मित्रश्च मायन्द्रश्च मे वरुणश्च मायन्द्रश्च मे वस्ता च मायन्द्रश्च मे आदित्यश्च मायन्द्रश्च मे धूश्च मायन्द्रश्च मे बुधिश्च मायन्द्रश्च मे मूर्धा च मायन्द्रश्च मे प्रजापतिश्च मायन्द्रश्च मे इति रुद्राध्यायेन नमके चमके षष्ठोऽनुवाकः ॐ नमो भगवते रुद्राय हरः ॐ नमो संयुक्ताय च हनन्याय च नमो कृष्णवे च प्रमृषाय च नमो धूताय च प्रहिताय च नमो निषण्डिने च युषिणे च नमस्ते शवे च युधिने च नमः स्वायुधाय च सुरन्मने च नमः स्तुत्याय च भक्त्याय च नमः काट्याय च नित्याय च नमः स्तोत्याय च सरस्याय च नमो नाट्याय च वैशन्ताय च नमः कोप्याय च भट्टाय च नमो भस्याय च वर्षाय च नमो भेद्याय च विद्युत्याय च नमो इंद्रियाय च तप्ताय च नमो वात्याय च रेश्मयाय च नमो वास्तव्याय च वास्तवाय च हरः ॐ अपुंसश्च मे रश्मिश्च मे अदाभ्यश्च मे अधिपतिश्च मामुपादंश्च मे अन्तर्यामश्च मायिन्द्रवायुवश्च मे मैत्रावरुणश्च मा अश्वेयश्च मे शरीरस्तानश्च मे चक्रश्च मे वर्गे च मे अग्रयणश्च मे वैश्वानरश्च मे मरत्रयाश्च मे मायिन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे प्रातिपदश्च मे हार्योदरश्च मे रुद्राध्यायेन नवके चमके सप्तमोऽनुवाकाः ॐ नमो भगवते रुद्राय हरः ॐ हर हर नमः सोमाय च रुद्राय च नमः ताम्राय च रुद्राय च नमः शृङ्गाय च पशुपतये च नमो उग्राय च भीमाय च मौक्रे वदाय च दूरे वदाय नमो हन्त्रे च हनियसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमस्तारकाय नमः शम्भवे च मयोपवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेजाय च तुल्याय च नमः कार्याय च कार्याय च नमः करणाय च चरणाय च नमः आधर्याय च लाद्याय च नमः षष्ठाय च प्रेम्याय च नमः सिकत्याय च प्रहायाय च अध्यायेन नमके जमकेत्यष्टमोऽनुवाकः इत्यष्टमोऽनुवाकेन षोडशोपचारपूजां भवेयुः हरः ॐ नमो हिरण्याय च प्रगत्याय च नमः शिवाय च क्षयाय नमः भगवद्भिने च नमस्तये च नमस्तस्राक्षाय च शतधन्वने च नमो ईशाय च शिविष्टाय च नमो वेविष्टमाय च सुमते च नमो
शीघ्राय च नमः शीघ्रियाय च शिभ्याय च नमो ऊर्ध्वर्याय च सौम्याय च नमः पर्णाय च पर्णशुद्धाय च नमः पदर्माणाय च विघ्नले च नमो अनकिरते च प्रज्ञते च नमो वक्यकेभ्यो देवानागं हृदयेभ्यो नमो विच्युन्मगतेभ्यो देवानागं हृदयेभ्यो नमो अनिधत्येभ्यो देवानागं हृदयेभ्यो नमो विनत्येभ्यः देवानागं हृदयेभ्यः हरः ॐ अग्निश्च मे गर्भश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे भरते च मे अयश्च मे विरेश्च मे दंश्च मे शक्रेरङ्गुलयो दिशश्च मे यज्ञेन कल्पताम् स्तोमश्च मे सोमश्च मे यश्च मे दैता च मे तपश्च मारुतंश्च मे रुदञ्च मे शक्तिश्च मे अर्थश्च मायेवश्च मे विदिश्च मे गतिश्च मे इति रुद्राध्यायेन नमके चमके नवमो नुवाकेन षोडशोपचारपूजां भवेयोः हरः ॐ राधे अन्धसस्पदे दरिद्रं नीललोहिता येषां वर्षाणामेषां शोणाभैर्मारोमो येषां किञ्जना ममद ध्याने रुद्रशिवातनो शिवा विश्वभवेशने शिवा रुद्रस्य वेशने दयानो प्रणदीवसे युणागुं रुद्राय तपसे कपत्तिने जयद्वीराय परवर महेमतिं यदानशमसर्देवये चतुष्मने विश्वं बुद्धं ग्रामे अस्मिन्ननातरं रुद्रोतनोमय जयद्वीराय समदा विनेमते यज्जयोक्षामराय च पितातलस्यावतमर्थप्रणीतो मानो महन्तवतमानोऽनभगं मानवक्षन्दवतमानवक्षितम् मानो वदे पितरमोदनादलं प्रयामानस्तनमहरद्ररेरिषः मानस्तोगेतनयमानो आयुषमानो घोषमानो अश्वेशरीरिषः देवान्मानो रुद्रभावितो भजिर्हविष्वन्तो नमसा विदेमते आराते वोग्न उदपुरुषग्निक्षेद्वेराय सुम्नमस्मेदे अस्तु रक्षाचनो अधिकदेवः बृह्यदानश्चर्मयश्चद्विवरः आह श्रहेशदं गण्डसमालिमानान्दगण्डभीमः रुडाचरित्रे रुद्रस्तवारण्यन्त्यस्मिन्यो बन्धुसैनाः परिणो रुद्रस्य हेतिर्नक्तो परिक्लेशस्य धर्मद्रगायोः अवस्थिरा भगवद्भस्मश्वमेणस्तोकायतनयाय मृडया मेघस्तमा शिवतमा शिवो नस्तु भनाभुव परमे रुक्षायं विनाय कृण्वसाचल विनागं विप्रदागहे विकिलितमनोहितमनस्ते अस्तु भगवः यास्ते सहस्रे यस्मिन्यो बन्धुदाः सहस्राणि सहस्रशो भावोस्तमहेतयः पार्श्वाणि गर्भाष्टमे वस्ताष्टमे प्रवेशमे द्वितीयाष्टमे द्वितीयमे पञ्चामीष्टमे त्रिवस्ताष्टमे त्रिवस्ताष्टमे तोयवाष्टमे तोयवीष्टमे पष्टवाष्टमे पष्टवीष्टमे भुक्षाष्टमे वशाष्टमे ऋषदश्चमे मे वेहश्चमे नट्वाञ्चमे धेनुश्चमायुर्नेन कल्पताम् प्राणयज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षो यज्ञेन कल्पताम् श्रोतं यज्ञेन यानो यज्ञेन कल्पताम् इति रुद्राध्यायेन नमके चमके दशमोऽनुवाकेन षोडशोपचारपूजां भवेयुः हरः सहस्राणि सहस्रशो ये रुद्राणि भूम्याः तेषागुं सहस्रयोजने वरन्वारिरन्वसे अस्मिन् महान्तर्वे भवादे लीनं प्रीपाशिति घण्टाः
अङ्गिनः या एतावन्तश्च भुजागुञ्चिश्च दिशो रुद्रोमितस्तिरे तेषागुं सरसयोदरे वदन्मारुतन्वसे नमो रुद्रेभ्यो ये प्रविशाम्येन्द्रदिक्षे ईर्वेशामन्नं वार्तो वर्षविसवस्तेभ्यो दश दक्षिणो नमस्ते विष्णो त्र्यम्बकं भजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव वन्दना मृत्योर्मुक्षेमामृतात् यो रुद्राग्नयोऽप्सरेषु रुद्रा विश्वा भुवना विवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमेकं दाशुर्मृत्योर्मत्याय हन्तवे तायज्ञस्य मायया सर्वानमयजामहे पृथ्वे स्वाहा पृथ्वे स्वाहा प्राणानां मन्त्रिषु रुद्रो माविशान्तकः तेनान्येनाप्ति शान्ति शान्तिः सर्वशान्तिरस्तु शान्तिर्भवतो सर्वे जनाः सुखिनो भवन्तो लोका समस्ता सुखिनो भवन्तो समस्त सन्मङ्गलानि भवन्तो शुभमस्तु मङ्गलमस्तु ॐ एकाच मे दृश्यश्च मे पञ्चच मे सप्तच मे नवच मे एकादश मे त्रयोदश मे पञ्चदश मे शतच मे नवदश मा एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयोस्त्रिंशश्च मे चतुष्टश्च मे अष्टौच मे द्वादश मे षोडश मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्विंशश्च मे अष्टाचत्वारिंशश्च मे वाजश्च प्रथमश्च बीजश्च गुरुश्च सुवश्च मूर्धा च विस्मिनश्च त्रयश्च भुवनश्च भुवनश्चाधिपतिश्च ीडादेवभूर्णोरज्ञानि प्रहस्वयत्तामदानि शतंशेषद्विश्वे देवासोक्तवाचः प्रथमे मातर्मामाहि वंशे मधुरनश्ये मधुरनश्ये मधुवक्षामि मधुनवन्धेमेभ्यो वाचमुद्राशुभं शिष्यसैन्याः मनसे वस्तम्मा देव अबन्धुषो पितरो न वदन्तु ॐ शान्ति शान्ति शान्तिः सर्वशान्तिरस्तु शान्तिर्भवतु सर्वे जनाः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु समस्त सन्मङ्गलानि भवन्तु शुभमस्तु मङ्गलमस्तु ॐ सहस्रशीर्षः पुरुषः सहस्राक्षात् सहस्रवात् स भूमिं विश्वकर्त्वा अत्यधिष्ठदशाङ्गलं पुरुष एवेदकं सर्वम् यद्भूतं यश्च भूयं उदाम्बुरत्वशेषानः यन्नैनातिरोहते एतावानस्य महिमा अनोजायापुरुषः पादोश्च विश्वाभूतानि त्रिपादश्चामृतं दिवि त्रिपादोतौ नयपुरुषः पादोस्तेहाभवात्पुनः तथा विश्वन्यक्रामः शासनालशने अभि तस्मात् विराजजायत विराजो अधिपुरुषः सजातो अत्यरिष्टत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषाः देवायज्ञमदन्मद वसन्तो अस्य विशिराजम् ग्रीष्मैत्पश्यर्तविः सप्ताशासन्मदयः त्रिसप्तसमितकृताः देवायज्ञं धन्वानाः अवत्नं वरुषं पशुं परं यज्ञं वैशे प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद्यज्ञा सर्वभूतः ब्रह्मदं वशराजम् पशोगं सागं शक्रे वायुव्या अरण्याग्राम्याश्च ये तस्माद्यज्ञा सर्वभूतः
व्रजस्सामानि जग्निरे छन्दागुंसुजग्निरे तस्मात् यदुस्तस्मादजायत तस्मादस्मादजायन्त एके च तपयागतः गावः जग्निरे तस्मात् तस्माद्यावयः यत्पुरुषं यदतः कलिताभ्यागुजयन् बाहुरोपादवश्चने ब्राह्मणोऽयमुखमासीत् बाहोराजन्यकृतः पूरोददश्च यद्वैषः तदजागुं शूद्रो अजायत चन्द्रमानसो जातः चक्षुस्तूर्यो अजायत मुखा इन्द्रश्च अग्निश्च प्राणद्वारजायत नाभ्याशिदन्तरिक्षं विष्णो देवसमवर्तत पद्या भूमिर्दिशस्तोत्रात् तदा लोकागं न कल्पयन् वेदाहमेतं पुरुषं महन्तम् आदित्यवर्णं तमसत्त्वभारै सर्वाणि रूपाणि विचित्तधीरः नामानि कृत्वा विवदन्यनास्ते दाता पुरस्तावदाधार शक्रपवित्रैन्द्रः तमेवं विद्वानं हृदय भवति नान्यपन्थायनाय विद्यते यज्ञेन यज्ञमय सन्तु देवाः तानि धर्माणि प्रमाण्यासन् तेन नाकं महिमानसरन्ते यत्र पूर्वे सन्ति देवाः अदसम्भूतभृमेरसाश्च विश्वकर्मण समवर्तदादे तस्य दुःसाभिरूपमेते तत्पुरुषश्च विश्वमाधानमग्रे वेदाहमेतं पुरुषं महन्तम् आदित्यार्णं तमसत्परस्तात् तमेवं विद्वानं हृदये भवति नान्यपन्था विद्यदयनाय प्रजापतिश्चरति गर्भेरन्तः अजायमानो बहुधा विजायते तस्य धीरापरिजानन्ति योनिः मरीचीना परमिष्यन्ति वेदसः यो देवेभ्यो आदपते यो देवानां पुरोहितः पूर्वयो देवेभ्यो नादः नमो रुद्राय ब्रह्मणे रुचं ब्रह्मं जनयन्तः देवा अग्रे ददत्ब्रुवन् यस्वैवं ब्राह्मण विद्यात् तस्य देवा सन्मते ग्रीशरे लक्ष्मीश्च भक्त्याः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्यर्थम् मनीषानः ॐ दशयोरारुणीमहे गातुं यज्ञाय गातुं यज्ञवदये दैवी सत्तिरत्नः स्वस्तिर्मानशभ्यः पूर्वं दिगातुमेजयम् सन्नास्तु त्रिवरे शङ्करेश्वरे ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्वभान् भवस्वभाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय भ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यो सर्वेभ्यो नमस्ते सर्वरोगेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे अस्तु सदा शिवो इति पञ्चब्रह्ममन्त्रेण शक्रोदकेन स्नापयामि ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय गुरुर्मा अमृतङ्गमय ॐ सहरा भवतो सहरो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः सम्पदे नमः पार्वती शिवेश्वर महादेव श्रीमद् जगद्गुरु पंचाचार्य महाराज की
सिद्धलिंग शिवाचार्य महाराज की जय। श्रीमद् जगद्गुरु सिद्धेश्वर शिवाचार्य महाराज की जय। श्रीमद् जगद्गुरु मरणाराध्य शिवाचार्य महाराज की जय। श्रीमद् जगद्गुरु मरण सिद्धराज देशिकेन्द्र शिवाचार्य महाराज की जय। श्रीमद् जगद्गुरु सिद्धलिंग राज देशिकेन्द्र शिवाचार्य महाराज की जय। गौरी अन्नपूर्णा महामाता की जय। संपदे नमः पार्वती पदे शिव हर हर महादेव। ब्रह्ममुरारि सुराचितलिङ्गं निर्मलभाषितं जन्मज दुःख विनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं ब्रह्ममुरारि सुराचितलिङ्गं निर्मलभाषितशोभितलिङ्गम् जन्मज दुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् ब्रह्ममुरारि सुराचितलिङ्गं निर्मलभाषितशोभितलिङ्गम् जन्मज दुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवमुनि प्रभरार्चितलिङ्गं कामदहनु करुणाकरलिङ्गम् रावणदर्पविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् सौंड शुद्ध सुगन्ध सुलेपितलिङ्गं बुद्धिविवर्धन कारणलिङ्गम् शुद्ध सुगन्ध सुलेपितलिङ्गं बुद्धिविवर्धन कारणलिङ्गं शुद्ध सुलासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं दक्षसुयज्ञविनाशकलिङ्गं कनकमहामणिभूषितलिङ्गम् फणिपतिवेश्वरशोभितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् ब्रह्ममुरारि सुरार्चितलिङ्गं निर्मलभाषितशोभितलिङ्गम्
सदा शिवलिङ्गम् अष्टदळ परिवेष्टितलिङ्गम् सर्वसमात्मवकारणलिङ्गम् अष्टदळ परिवेष्टितलिङ्गम् सर्वसमात्मवकारणलिङ्गम् अष्टदरिद्रविनाशकलिङ्गम् प्रार्थनवादि सदा शिवलिङ्गम् ब्रह्ममुरारिसुरार्चितलिङ्गम् निर्मलवाञ्छितशोभितलिङ्गम् जन्मजदुःखविनाशकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् सुरगुरु सुरवर पूजितलिङ्गम् सुरवनपुष्प समाचितलिङ्गम् परमपरं परमानन्दलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् ब्रह्ममुरारिसुरार्चितलिङ्गम् निर्मलवाञ्छित शिवलिङ्गम् प्रणमामि सदा शिवलिङ्गम् ಅಭಿಷೇಕ ಮುಗಿದೋರಿ ಪೂಜಾದವ್ರಿಗೆ ಎಷ್ಟೋ ಪ್ರಾಣ ಹಾಕುತ್ತಾರೆ. ಅಭಿಷೇಕ ಮುಗಿದಿರೋದು ನಮಸ್ಕಾರ ಮಾಡುವವರಲ್ಲಿ ನಮಸ್ಕಾರ ಮಾಡುವವರಲ್ಲಿ ಹಿಂದಿಗಳ ಕಡಗತ್ರಿ ಕೆಳಗಡೆ ಬನ್ನಿ ಶರ್ಟ್ ಹಾಕೊಂಡ್ ಬರ್ಬೇಡ ಅಂತ ಹೇಳ್ತಿದ್ದೆ ತಾನೆ.